येनाक्षरतमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। भाष्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रागुन्ति च निर्गुणैर्महर्षिभिरहर्षिभिं स्तोत्रयमानोक्तगुणो विदुर्विजयकैतराम्। प्रकरणानुसारम् इदानीं ऋषेः काश्यपस्य इति सूत्रम् आरब्धम् अस्माभिः। तत्र विवरणम् अपि कृतमस्ति। रलोव्युपधात् इति सूत्रम् आनुषङ्गिकं सूत्रं तत्र आचार्यः स्मारितवान्। पूर्वम् आगतम् आसीत्। तस्य आधारेण तत्र रलोव्युपधात् हलादेः संश्च इति सूत्रेण तत्र इट् सहितत्वा अनन्तरम् इट् सहित सन् विकल्पेन किद्वद्भावविधायकं सूत्रम् आचार्यः अत्र स्मारितवान्। रलोव्युपधात् इति तत्र कित्वं भवति इति उक्तं। विकल्पेन कित्वं तद् आधारेण किद्वद्भावः भवति चेत् द्युतित्वा इति इत् अस्ति चेत् द्युतित्वा अकित् अस्ति चेत् द्योतित्वा इति रूपद्वयं तत्र ह्यः अस्माभिः चर्चितमेतत्। एवमेव लिखधातोः अपि द्विधा रूपाणि भवन्ति। कथं तत्र यदि त्वा इत्यस्य एवमस्ति कित् अस्ति इति कित् अकित्वद्भावः कित् नास्ति इति वस्तुतः कित् अस्ति, परन्तु तत्र अतिदेशः अकित् भावस्य अतिदेशः, तर्हि लिखित्वा इति भवति, अन्यथा लिखित्वा इति भवति। यदा कित् अस्ति चेत् लिखित्वा तत्र गुणः न भवति, कित् अस्ति चेत् गुणः न भवति, कित् नास्ति इति भावयति तर्हि गुणः भवति, तत्र लिखित्वा इति भवति। तत्र तेषां तत्र रलन्दात् इति किमर्थम् इति प्रश्नः पृष्टः। रलः इति किमर्थं, तद् वस्तुतः एतस्य सूत्रस्य दलप्रयोजनं नास्ति, रलोव्युपधात् इति सूत्रस्य दलप्रयोजनमस्ति। रलोव्युपधात् इति सूत्रस्य दलप्रयोजनम् अत्र प्रतिपादयति। तद् परन्तु आनुषङ्गिकम् अत्र अयं विषयः चर्चितः इति कृत्वा आचार्यः तस्मिन् विषये अपि दलप्रयोजनम् अत्र उच्यते आचार्येण। रलः इति किम्? रलः इति रलोव्युपधात् इति सूत्रे रलः इति किमर्थम् इति प्रश्नः। तत्र तस्य उत्तरम् उक्तम्। एकक्षणं वयं रलोव्युपधात् इत्येव पश्यामः। एकक्षणे इदानीम् एतत् पश्यतु। अत्र रलः इति किमर्थम् इति प्रश्नः आगतः। रलः इति अस्मिन् सूत्रे रलः इति किमर्थम् इति तत्र तस्य उत्तरम् उक्तं। रलः इति यत्र धातु रेफान्तः वा भवतु अन्यथा ल अन्ते भवतु तत्रैव अयं नियमः भवति। अन्यत्र तु अकिद्वद्भावः नास्ति, अकित् एव मन्येत। यदा उदाहरणाय तत्र सेवित्वा इति उदाहरणं दत्तं। तत्र सेवित्वा इति तत्र सिव धातु अस्ति। सिव धातोः विषयः अत्र अस्ति। अत्र पश्यतु, सेवित्वा इति सिव धातु। सिव धातोः इट् सहितत्वा परे भवति सिव इत्वा इति भवति। तत्र गुणः भवति पुगन्तलघुपथस्य इति सिव सेव भवति सेवित्वा इति रूपं भवति। कारणं तत्र कित् अस्ति चेदपि अकित् भावः भवति, तत्र वैकल्पिकं नास्ति, तत्र वैकल्पभावः नास्ति, तत्र अकित्वद्भावः भवति। नक्त्वा सेट् इति सूत्रम् अस्माभिः स्मरणीयं। नक्त्वा सेट् इति सूत्रं महत्त्वपूर्णमस्ति। इट् सहित त्वा अकित् अस्ति, कित्वद्भावः नास्ति, कित् नास्ति। अग्रे पश्यामः। व्युपधात् किम् इति प्रश्नः पृष्टः। व्युपधात् किम् इति तस्य उत्तरम् उक्तम्। अर्थात् व्युपधात् इति इ उ उपधायाम् इति किमर्थम् इति तत्र व्युपधात् इति किमर्थम्, इकारः अथवा उकारः उपधायाम् अस्ति। यदि इकारः उकारः उपधायां नास्ति
तत्र तु न भवति, तत्र तु एतत् न भवति। तत्रापि अस्ति, एवमस्ति, व्युपधात् इति अस्ति। तत्र व्युपधात् इत्यस्य उदाहरणं तत्र किम् उदाहरणं दत्तमस्ति? तत्र व्युपधात् इत्यस्य प्रत्युदाहरणमस्ति वर्तित्वा इति प्रत्युदाहरणमस्ति। वर्तित्वा इति प्रत्युदाहरणं हलन्तधातुः अस्ति। तत्र हलन्तधातुः अस्ति। अनन्तरं तत्र किं किम् अस्ति? किं वर्त धातु, तस्य प्रत्युदाहरणं दत्तमस्ति। तत्र वृ इति अस्ति तस्य, तत्र इकारः वा उकारः वा उपधायां नास्ति इति वर्तित्वा इति भवति। एवम् अन्य उदाहरणानि द्रष्टव्यानि। हलादेः इति किमर्थं? हलादिधातु किमर्थम् इति उक्तं? तत्र उदाहरणम् उक्तं, यदा यस्य हलादि नास्ति तत्रापि अयं नियमः न प्रवर्तते। तदर्थमेव तत्र इषु धातु दर्शितम्। इषु धातोः येषित्वा, तत्रापि अकिद्वद्भावः, येषित्वा इति गुणः भवति। सेट् किमर्थम् इति उक्तम्? इट् सहितधातूनामेव अयं विषयः भवति, अन्यत्र नास्ति। भुक्त्वा, एतत् सर्वं रलो विवधात् इत्यस्य दलप्रयोजनम्, अन्यदलप्रयोजनानि। तत्र वयं सेट् इति किमर्थम् इति प्रश्नः। सेट् इट् सहित इति भुक्त्वा इति उक्तं। तत्र सेट् इति किमर्थम् उक्तं? तत्र भुजधातोः तस्य इट् नेट् अस्ति, तद् भुक्त्वा इति रूपं भवति, तत्र किद्वद्भावः भवति। एवं तानि प्रत्युदाहरणानि, तस्य दलप्रयोजनं च उक्त्वा आचार्यः वसतिक्षुधोरिट् इति सूत्रमपि तत्र स्मारयति। एतानि सूत्राणि पूर्वं चर्चितानि सन्ति, परन्तु इदानीम् अत्र सन्दर्भवशात् इदं सूत्रम् अत्र चर्च्यते। तत्र एवमस्ति, एकक्षणं वयं पश्यामः, तं सूत्रं पश्यामः। वसतिक्षुधोरिट् इति सूत्रमस्ति, तत् सूत्रमपि दर्शयामि अहम्। एतत् पश्यतु, एतं सूत्रं पश्यतु। वसतिक्षुधो, वसतेः क्षुधेश्च त्वानिष्ठयोः इडागमः भवति इति उक्तं। तत्र स्मारयति आचार्यः। इट् विधायकसूत्रमस्ति, तस्य स्मरणं कारयति। इदं सूत्रं कस्मै, अर्थात् वसुधातोः क्षुधधातोः त्वाप्रत्यये परे अथवा निष्ठासप्तकप्रत्यये परे इट् भवति, अर्थात् तवतु प्रत्यये परे च, अर्थात् त्वाप्रत्यये परे, तवतु प्रत्यये परे, तप्रत्यये परे, तदेव त्वानिष्ठयोः इति उक्तं। निष्ठाप्रत्ययो इत्युक्ते त्वा तवतु, तत्रापि इट् भवति इति उक्तं। तत्र उषित्वा इति उदाहरणं तत्र दर्शितमस्ति, तस्य कृते त्वा प्रत्ययः। तत्र एवमस्ति, वसनिवासे इति धातु, इतः पूर्वम् अस्माभिः दृष्टमस्ति। वसनिवासे इति धातु, तस्मात् त्वा प्रत्ययः भवति, इडागमः भवति, वस इत्वा इति भवति। वस इत्वा इति तत्र भवति। वस एतादृशमेव तत्र पश्यतु, वस अनन्तरम् इत्वा इति भवति, वस इत्वा इति भवति। तत्र सम्प्रसारणं भवति। सम्प्रसारणं भवति चेत् नक्त्वा सेट् इति अकिद्वद्भावः, तस्य पुनः किञ्चित् प्रक्रिया अस्ति। तत्र वकारस्य सम्प्रसारणं भवति। वकारस्य सम्प्रसारणं भवति चेत् तत्र उकारः भवति, वचि स्वपि यजादीनाम् इति तत्र भवति। तर्हि उ भवति, आ भवति, अनन्तरं स भवति, अनन्तरम् इत्वा इति भवति। पश्यतु, सम्प्रसारणाच्च इति सूत्रेण तत्र पूर्वरूपे एकादेशः भवति, उस् इति भवति, इत्वा इति भवति। सकारस्य षकारादेशः भवति। सकारस्य षकारादेशे शसि वसि खसीनां च इति सूत्रेण, शसि वसि खसीनां च इति सूत्रेण सकारस्य षकारादेशे एवं रूपं भवति, उषित्वा इति एकं रूपं तत्र दर्शितमस्ति। एतावदेव तस्य विवरणमस्ति, उषित्वा इति। तदनन्तरम् अपरमेकं दत्तमस्ति, क्षुधित्वा क्षोधित्वा इति। तत्र धातुः अस्ति क्षुध बुभुक्षायाम् इति धातु। क्षुध बुभुक्षायाम् इति धातोः एवं रूपमस्ति। अहं केवलं वदामि, कारणं यदा सर्वं लिखित्वा दर्शनीयम् इति नास्ति।
कारणं भवन्तः जानन्ति एतत् यत्र किद्वद्भावः भवति तत्र गुणः न भवति, यत्र अकित् भवति तत्र गुणः भवति। एतत् देस्य बेसिक् प्रिन्सिपल्। यदि यदि त्वा इति कित् कित् अस्ति, त्वा इति कित् प्रत्ययः अस्ति, तत् कित् प्रत्ययः इति मन्यते तर्हि गुणवृद्धिः न भवति। अनन्तरं तस्य किद्वद्भावः नास्ति, अकिद्वद्भावः भवति तर्हि तत्र गुणः भवति इति बेस्। सर्वत्र तदेव बेस् अस्ति, अन्यत् किमपि नास्ति अत्र। तर्हि तदर्थं भिन्नभिन्ननियमाः भवन्ति, भिन्नभिन्नसूत्राणि भवन्ति सन्दर्भानुसारं। तत्र क्षुतबुभुक्षायाम् इति अस्ति, तत्रापि एवमेव अस्ति। वसति क्षुधोरिट् इति सूत्रेण इटागमः भवति। तर्हि क्षुध इट्, क्षुध इत्वा इति भवति। नक्त्वा सेट् इति सूत्रेण तस्य अकिद्वद्भावः भवति। परन्तु तत्र एवं नियमः, तत्र एवं भवति, रलो व्युपधात् हलादेः इति संश्च इति विकल्पेन किद्वद्भावः भवति। तत्र विकल्पेन किद्वद्भावः भवति। तर्हि कित्वपक्षे क्षुधित्वा इति रूपं भवति, अकित्वपक्षे क्षोधित्वा इति रूपं भवति। एवं रूपद्वयम् इति रूपद्वयं भवति तत्र। पुनः ततोपि अग्रिमम् अस्ति अंचेः पूजायाम्। अंचेः पूजायाम् इति अस्ति एकं सूत्रम्। एतत् सर्वं पूर्वं चर्चितसूत्राणि, अहं पुनः वारं वारं तदेव वदामि। एतत् किमपि नवीनं सूत्रं किमपि नास्ति, परन्तु अस्माभिः अधीतं वा न वा इति भिन्नः विषयः। इदानीं पश्यतु, इदं सूत्रम् अंचेः पूजायाम् इति सूत्रमस्ति। अंचेः पूजायाम् इति सूत्रं किम्? अंचेः पूजायाम् अर्थे अंच धातोः वैशिष्ट्यं नाम एकं तु गत्यर्थे भी अंच धातुः अस्ति, पूजनार्थे भी अंच धातुः अस्ति। अंचु गतिपूजनयोः इति धातोः अर्थः। अंच धातोः अर्थद्वयं किं किम् अस्ति तत्र? एकं तु पूजार्थः, अपरं तु गत्यर्थः इति अर्थद्वये अंच धातोः प्रयोगः भवति। तर्हि अंचेः पूजायां तत्र पूजार्थे किं भवति इति उक्तम्। अंच धातोः पूजायां तत्र नित्यम् इट् भवति इति उक्तम्, इडागमः भवति। अंचेः पूजायाम् अर्थे त्वानिष्ठयोः इडागमः भवति इति उक्तम्। तर्हि तस्मारयित्वा आचार्यः तत्र रूपं दर्शयति। अंचित्वा इति अस्ति, पूजयित्वा इत्यर्थः। अंचित्वा, अंच धातोः तत्र त्वा प्रत्ययः भवति। तत्र अंचेः पूजायाम् इति वस्तुतः उदित् अस्ति, उदित् अस्ति। उदित् अस्ति चेत् विकल्पेन इडागमः भवति। अग्रे वयं पठामः तत् सूत्रम्, उदितो वा इति सूत्रं वयं पठामः। उदित् उकारः इत् भवति, अंजु धातु उदित् अस्ति। अंजु अन्ते उकारः अस्ति, तद् इत् अस्ति, इत्संज्ञकः अस्ति। अंजु इति धातु, तर्हि उदित् धातु अस्ति। तर्हि तत्र विकल्पेन किं भवति? इडागमः भवति। तस्य नित्यम् इडागमः इति अनेन सूत्रेण विधीयते। अंचेः पूजायाम् इति। अंचेः पूजायाम् अर्थे त्वानिष्ठयोः इडागमः नित्यं भवति इति अस्ति। तत्र तदेव तत्र पुस्तके दर्शितमस्ति। इदानीं भवन्तः अपि द्रष्टुं शक्नुवन्ति। उदितो वा इति त्वा प्रत्यये विकल्पः प्राप्तः निष्ठायाम् इति अस्ति। अत्र उदितो वा इति सूत्रेण अत्र विकल्पेन भवति इडागमः, तस्य नित्यं करोति अंचेः पूजायाम् इति सूत्रेण। तर्हि अत्र त्वानिष्ठयोः इति इडागमः भवति। तर्हि अंचित्वा इति रूपं भवति। एतत् पश्यतु, अंचित्वा, अंच त्वा इडागमः, अंच इ त्वा अंचित्वा इति तत्र रूपं भवति। तदनन्तरं तत्र यदा यदा गत्यर्थे तु पूजार्थे एवं अंचित्वा इति भवति। गतौ तु अक्त्वे इत्यपि इति। गतौ तु इत्युक्ते गति अर्थे उदितो वा इति सूत्रेण इटागमः भवति, विकल्पेन भवति। तर्हि अंचित्वा इति एकं रूपं भवति।
विकल्पेन इडागमः भवति खलु विकल्पेन इडागमः भवति चेत् एकं रूपं किं भवति अंजित्वा इति भवति द्वितीयं रूपं किं भवति द्वितीयं रूपम् अक्त्वा इति भवति अक्त्वा इति द्वितीयं रूपं भवति कथं तत्र एवं भवति खलु अहं दर्शयामि अ न च इति भवति पश्यतु अञ्ज अञ्ज इति अहं भिन्नं भिन्नं सेपरेट् लिखितवान् अञ्ज अनन्तरं त्वा तत्र इडागम अभावपक्षः तर्हि किं भवति त्वा इति भवति अञ्ज त्वा इति तिष्ठति अञ्ज त्वा इति स्थिते तत्र किं भवति अञ्ज त्वा इति स्थिते अनिदितां हल उपधायाः किमिति इति सूत्रेण अत्र अनुनासिकस्य नकारस्य लोपः भवति तर्हि अ च अनन्तरं त्वा इति भवति चकारस्य चोः कुः इति सूत्रेण कुत्वं भवति तर्हि किं भवति आ क त्वा इति भवति मिलित्वा किं रूपं भवति अक्त्वा इति रूपं भवति तदेव अत्र दत्तमस्ति अक्त्व इत्यपि इति दत्तमस्ति अक्त्व इत्यपि इति एतत् लुभित्वा लोभित्वा इति अपरम् उदाहरणं दत्तमस्ति लुभ विमोहने इति धातु लुभ विमोहने इति तत्र अस्ति तत्र सूत्रमपि अस्ति लुभ विमोहने इति अत्र पश्यतु तदपि पूर्वम् आगतं सूत्रं स्मारयति लुभ विमोहने इति एतदस्ति लुभोः विमोहने अर्थे वर्तमान त्वानिष्ठयोः इडागमः भवति इति उक्तम् तत्र लुभ धातु तुदादिगणे अस्ति लुभ विमोहने इति अस्ति तत्र त्वा प्रत्ययः भवति धातोः विमोहने अर्थे लुभो विमोहने इति इडागमः भवति तत्र विकल्पः अस्ति तत्र विकल्पस्य पुनः नित्यं भवति इडागमः यत्र विमोहनार्थः भवति तत्र किं भवति इति उक्तं तत्र नित्यम् इडागमः भवति तत्र वर्तमानात् त्वा इति इडागमः भवति तर्हि लुभित्वा इत्यपि रूपं भवति लोभित्वा इत्यपि रूपं भवति तत्र नक्त्वा सेट् इति सूत्रेण अकिद्वद्भावः भवति चेत् पुनः तं बाधित्वा रलोपिपदा संस्था इति विकल्पेन किद्वद्भावः भवति विकल्पेन किद्वद्भावः अत्र अस्ति विकल्पेन किद्वद्भावः अस्ति इति कृत्वा रूपद्वयं भवति रलोपिपदात् इति सूत्रं स्मरतु तत्र विकल्पेन किद्वद्भावः कित्पक्षे लुभित्वा किदभावपक्षे अकित्वपक्षे लोभित्वा इति रूपद्वयं तत्र भवति अविमोहने अर्थे विमोहनार्थः न भवति तर्हि तत्र तु किं न भवति तत्र इडागमः न भवति लुभ त्वा तत्र किं भवति लुब्ध्वा इति रूपं भवति लुब्ध्वा तत्र एवमस्ति लुभ धातु अस्ति खलु अहं दर्शयामि लुभ धातु भवति तत्र एवं भवति लुभ इति अस्ति तत्र त्वा इति भवति एतदपि दर्शयामि त्वा इति लुभ त्वा इति अवशिष्यते लुभ त्वा इति अवशिष्यते चेत् तत्र लघुपदगुणनिषेधः त्वा इत्यस्य तकारस्य झषस्तथोर्धोर्धः इति एकं सूत्रम् एतत् सूत्रं हलन्तप्रकरणे वयं पठितवन्तः झषस्तथोर्धोर्धः इति सूत्रेण अत्र तकारस्य स्थाने धकारादेशः भवति तर्हि लुभ एवं भवति तकारस्य धकारादेशः भवति तकारादेशः भवति चेत् पुनः धातोः भकारस्य छलां जशोन्ते इति सूत्रेण जस्त्वं भवति चेत् किं भवति लुभ इति भवति लुभ ध्वा एवं भवति लुब्ध्वा इति रूपं भवति लुब्ध्वा इति भवति यथा त्वा इति प्रकरणं किञ्चित् दीर्घमस्ति अनन्तरं तस्य नियमाः अपि किञ्चित् काम्प्लिकेटेड् भवन्ति तद् किञ्चित् सावधानेन अस्माभिः द्रष्टव्यं भवति कारणं बहुशः
यदा पश्यतु कति रूपाणि जातानि। लुभित्वा इत्यपि रूपमस्ति, लोभित्वा इत्यपि रूपमस्ति, लुब्ध्वा इत्यपि रूपमस्ति। यदा त्रिधा रूपाणि भवन्ति तस्य नियमाः परिशीलनीयाः। एवमस्ति। तत्र तस्मादेव त्वा प्रत्ययस्य प्रकरणं सम्यक् अधीतव्यम् इति सर्वदा वदति। किमर्थम् इत्युक्ते तत्र भिन्नभिन्नरूपाणि भवन्ति, तत्र संशयः भवितुमर्हति। अस्तु, अग्रे गच्छामः वयम्। इदानीम् एतावत्पर्यन्तं तस्य विवरणं कृतं। तदनन्तरं वयम् अस्माकं एतावत्पर्यन्तम् अस्ति। लुभविमोहने इति इट्, अविमोहने तु लुब्ध्वा इति अर्थेऽपि भेदः अस्ति। तावदेव उक्त्वा इदानीं जृवृश्च्योः त्वि इति अग्रिमं सूत्रं। जृवृश्च्योः त्वि इति अग्रिमं सूत्रं। तत्र सूत्रस्य अर्थः अस्ति आभ्यां परस्य त्व इट् स्यात् इति उक्तम्। आभ्यां परस्य इत्युक्ते जृ धातु व्रश्च धातु, जृ धातु अनन्तरं व्रश्च धातु, एतयोः द्वयोः विषये उक्तं। समानविषयः तत्र किमस्ति, जृ धातु अनन्तरं व्रश्च धातोः त्वप्रत्यये परे इट् स्यात् इति इडागमविधायकं सूत्रम्। जृश् व्रश्चि इत्येतयोः त्वाप्रत्यये परे इडागमः भवति इति अस्ति। इडागमः भवति इति उक्तं तत्र। तत्र एवमस्ति, तत्र एवं तत्र किमर्थम् इत्युक्ते एतद् इडागमविधानम् इत्युक्ते तत्र जृष धातोः श्रुकः किति इति सूत्रेण तत्र निषेधः अस्ति। कित् निषेधः, इडागमस्य निषेधः अस्ति। एवमेवं व्रश्च धातोः स्वरति सूति सूयति खूयूदितो वा इति सूत्रेण तत्र विकल्पेन इडागमः अस्ति। एतयोः द्वयोः स्थाने नित्यम् इडागमः विधीयते अत्र। एवं भवन्तः जानन्तु। अर्थात् जृष इत्यत्र श्रुकः किति इति तत्र निषेधः प्राप्तः इडागमस्य, तत्र इडागमः विधीयते अपवादरूपेण। व्रश्च धातोः स्वरति सूति सूयति खूयूदितो वा इति सूत्रेण विकल्पेन इडागमः विहितः अस्ति। तस्मिन् स्थाने अपवादरूपेण च इदं सूत्रम्। एतस्य सूत्रस्य उद्देशः एवं द्विधा तस्य प्रयोजनम् अस्ति। तदर्थमेव इदं सूत्रम् आरब्धम्। जृ व्रश्च्योः त्वि इति सूत्रम्। तर्हि तत्र उदाहरणानि दत्तानि सन्ति। जृष वयोहानौ इति धातुः अस्ति। जृ व्रश्च्योः इति अस्ति। जृष इत्यत्र जृ इति अवशिष्यते, जृ इति अस्ति। जृ अनन्तरम् इत्वा इति अस्ति। जृ वयोहानौ इति जरा इत्यादि शब्दाः भवन्ति, वयं जानीमः। वयोहानौ इत्यर्थे तत्र पश्यतु, जृ धातु वयोहानौ इति जीर्यति इति शब्दं वयं जानीमः। जीर्यति इति रूपमपि वयं श्रुतवन्तः। तर्हि एवं जृ धातु भवति। जृ धातोः अयं प्रयोगः भवति। तत् जृ धातोः इ इडागमः त्वा सेट् जृ त्वा इति भवति। जृ त्वा इति भवति चेत् तत्र किं भवति, जृ त्वा इति स्थिते तत्र ऋकारस्य गुणः भवति। ऋकारस्य गुणः भवति चेत् जरित्वा इति भवति। नक्त्वा सेट् अकिद्वद्भावः, तर्हि जरित्वा इति रूपं भवति। जरित्वा सार्वधातुकगुणः, जरित्वा इति भवति। तत्र एक नियमः अस्ति, तदर्थमेव अहं दर्शितवान्। एकं सूत्रमस्ति, तन्मध्ये एकः नियमः अस्ति। व्रतो वा इति एकः नियमः अस्ति। व्रतो वा इति नियमानुसारम् अत्र सूत्रे इट् इत्यस्य विकल्पेन किं भवति, दीर्घः भवति। व्रतो वा इति एकं सूत्रमस्ति। एतत् पश्यतु, इदं सूत्रमस्ति।
व्रतो वा इति सूत्रम्। व्रतो वा इत्येव स्मरामि अहं, व्रतो वा इति सूत्रं स्मरामि। इट् विकल्पः भवति, इट् एकक्षरम् इट् विकल्पः भवति, अत्र स्यात् कदाचित्। पश्यतु अत्र वृतो वा इति अस्ति, इति इटः दीर्घविकल्पः, दीर्घः भवति, विकल्पेन दीर्घः भवति अनेन सूत्रेण। तर्हि किं भवति, ज री त्वा इति भवति एकं रूपं। यदि दीर्घः नास्ति जरित्वा इति भवति, इति रूपद्वयं भवति। तत्र वृतो वा इति तत्र तत् स्मरन्तु। एवमस्ति, एतदेव तस्य प्रथममुदाभ्यां परस्य एतदस्ति। द्वितीयम् उदाहरणम् अत्र अस्ति, व्रश्चित्वा इति उदाहरणमस्ति। व्रश्च धातु, ओ व्रश्चु छेदने इति धातु अस्ति। ओ व्रश्चु छेदने इति अस्ति। तस्य मुद्रणं छेदने इति अस्ति। एकक्षणम् अहं करिष्ये, दर्शयामि, धातुं दर्शयामि। छेदने इति अर्थे सूत्रे पश्यतु, अत्र एतदस्ति धातु, व्रश्च धातु अस्ति, वृश्चति, ओ व्रश्चु छेदने इति अस्ति धातु। वृश्चति, वृश्चतः, वृश्चन्ति इति अस्ति। व्रश्च धातु अस्ति। व्रश्च धातोः अपि एवमेवं रूपं भवति। व्रश्च धातु, व्रश्च धातोः इडागमः भवति, त्वा भवति, तर्हि अत्रापि इट् स्यात्। तत्र ओ व्रश्चु छेदने इति धातोः तत्र किं भवति, स्वरति सूति सूयति कूञ्युतितो वा इति विकल्पेन इट् भवति, तन् बाधित्वा अत्र नित्य इट् विधीयते। तर्हि व्रश्च इत्वा व्रश्चित्वा इति रूपं भवति। व्रश्च इत्वा व्रश्चित्वा इति तत्र प्रक्रिया भवति। व्रश्चित्वा इति रूपं, तद् तावदेव तस्य विवरणं करणीयमस्ति। वयम् अग्रे गच्छामः। तत्र अग्रिमं सूत्रमस्ति, उदितो वा इति सूत्रमस्ति। उदितो वा, तत्र इट् विकल्पेन इडागमविधायकं सूत्रं, विकल्पेन इट् विधीयते। एतत् सर्वं भवन्तः पश्यन्तु, एतत् सर्वसूत्राणि केवलं समानकर्तृकयोः पूर्वकाले इति सूत्रम् अस्य प्रकरणस्य अस्ति। तदनन्तरम् अग्रिम सर्वाणि सूत्राणि अन्य प्रकरणस्य रूपसिद्धिनिमित्तम् अत्र आचार्यः आनुषङ्गिकसूत्राणि अत्र दर्शयति। उदितो वा इति उक्तं तत्र। उदितो वा, उदितो वा इति सूत्रं पश्यामः वयं। तत्र पदद्वयम्, उदितः वा इति पदद्वयम्, उत्त इत्त यस्य सः इति उदित्। उदितो वा इति उत्त इत्त यस्य सः इति उदित्। तस्मात् इति उदितः इति पंचमी एकवचनं, वा इति अव्ययम्। यः धातुः उदित् भवति, अर्थात् धातोः अन्ते उकारः इत् भवति। यदा पश्यतु अत्र शमु, तमु, दमु इत्यादि धातवः, अत्र सर्वत्र अन्तिमवर्णः उकारः स्वरः, तस्य इत् संज्ञा अस्ति, तर्हि तद् उदित् इति उच्यते। एतादृशं येषां धातूनाम् अन्ते उकारः भवति ते सर्वे धातवः उदितः। तेभ्यः धातुभ्यः विकल्पेन इडागमः भवति। तेन विकल्पेन इडागमः भवति चेत् रूपद्वयं भवति तत्र। यदा शमु धातु भवन्तः पश्यन्तु, यदा इडागमः भवति शम इत्वा शमित्वा इति भवति, अन्यथा शान्त्वा इति रूपं भवति। तस्य प्रक्रियां वयं पश्यामः। अत्र पश्यामः,
तत्र तत्र उदाहरणम् अत्र पश्यतु। इदानीं एतस्य अधिकविवरणस्य आवश्यकता नास्ति, भवन्तः जानन्ति विकल्पे इट् भवति, तर्हि तत्र एकं रूपं भवति शमित्वा इति भवति। कथं? शमु धातु, शमु धातोः प्रयोगः, शमु तत्र शमु उपशमे इति धातु, शमु उपशमे इति धातु अस्ति। शमु उपशमे इति धातोः तत्र किं भवति? एवं शमु धातु, शमु धातोः विकल्पेन इडागमः, विकल्पेन इडागमः, तर्हि शम इत्वा अन्य सर्वं समानं शमित्वा इति रूपं भवति। पश्यतु, परन्तु तत्र यदि इडागमः नास्ति शम त्वा इति भवति, शम त्वा इति भवति चेत् वयं जानीमः तत्र कश्चन नियमः अस्ति, तदेव अत्र दर्शितमस्ति आचार्यः, किम्? अनुनासिकस्य क्विझलोः किङिति इति सूत्रम्। अनुनासिकस्य, पश्यतु अत्र, अनुनासिकस्य क्विझलोः किङिति इति सूत्रम्। इति सूत्रेण तत्र किं भवति? उबधादीर्घः भवति। अनुनासिकस्य क्विझलोः किङिति इति नियमः, यत् सर्वं पूर्वं चर्चितं। दीर्घः भवति, तत्र दीर्घः भवति चेत् तत्र किं शा इति भवति, उपधादीर्घः शा इति भवति, म भवति, त्वा इति भवति। पुनः मकारस्य किं भवति? मकारस्य स्थाने तत्र अनुस्वारः भवति, अनुस्वारस्य पुनः परसवर्णः भवति, मनुस्वारः परसवर्णः भवति चेत् शा न अनन्तरं त्वा इति भवति, मिलित्वा शान्त्वा इति रूपं भवति। तदेव अत्र रूपं दत्तमस्ति, शान्त्वा इति अस्ति। अस्मिन् प्रकरणे इतोपि एकम् उदाहरणं दत्तमस्ति, दिवु क्रीडा विजिगीषा इति। दिवु धातु वयं जानीमः, दिवु धातोः दीर्घार्थाः सन्ति। तत्र किं भवति? दिवु धातु अस्ति, दिवु इति मूलधातु उदित् अस्ति। दिवु धातु, क्रीडा विजिगीषा इत्यादिषु अर्थेषु दिवु धातु, दिवु धातोः इडागमः भवति चेत् इ त्वा इति भवति। तत्र पुगन्तलघुपदस्य इति गुणे किं भवति? देवी त्वा इति भवति, इति एकं रूपं भवति। अपरं रूपम् एवमस्ति, दिव धातु भवति, इडाभावपक्षः केवलं त्वा, तर्हि दिव त्वा इति स्थिते तत्र किं भवति? तत्र एकं नियमः अस्ति, च्वोः षूड् अनुनासिके च इति सूत्रं दृष्टमस्ति अस्माभिः पूर्वं चर्चितं सूत्रं। च्वोः षूड् अनुनासिके, भवन्तः नोट् कृत्वा स्थापयन्तु, तदनन्तरं सिद्धान्तकौमुदीं पश्यतु। च्वोः षूड् अनुनासिके च इति वकारस्य स्थाने ऊठ् इति आदेशः भवति, वकारस्य स्थाने ऊठ् आदेशः भवति, ऊठ् आदेशः भवति दि उ ता इति भवति। दि उ ता इति भवति चेत् अत्र दि प्लस् उ यणादेशः भवति, यणादेशः भवति चेत् द्यू इति भवति, द्यू इति भवति, द्यू अनन्तरं त्वा, एवं द्यूत्वा इति रूपं भवति, द्यूत्वा इति। तस्मादेव रूपद्वयं तत्रापि दिवधातोः द्यूत्वा इत्यपि रूपमस्ति, देवित्वा इत्यपि रूपमस्ति, इति रूपद्वयं भवति। अत्रापि उदित् धातुः अस्ति, दिवु इति उदित् धातुः अस्ति, इति उदाहरणद्वयम्। अग्रिमं सूत्रमस्ति क्रमश्च इति अग्रिमं सूत्रं, क्रमश्च त्वि इति सूत्रमस्ति। क्रमधातु, क्रमधातोः उपधायाः विकल्पेन दीर्घः भवति इति उक्तम्। क्रमधातोः उपधायाः वा दीर्घः स्यात् झलादौ त्वि प्रत्यये परे इति अस्ति, विकल्पेन दीर्घः भवति। कथा? झलादि अर्थात् त्वा इति इट् सहित रूपं भवति चेत् तत्र न भवति। क्रमधातोः इट् सहित रूपमपि अस्ति, इट् रहित रूपमपि अस्ति। इट् सहितमस्ति चेत् झलादि न भवति। झलादिं कदा भवति? यदा पश्यतु, क्रमधातु, क्रमधातोः कः अर्थः?
क्रमु पादविक्षेपे इति अस्ति, उदित् अस्ति, उदित् अस्ति, वयं जानीमः क्रमु पादविक्षेपे इति उदित् अस्ति। उदित् अस्ति चेत् समानकर्तृकयोः पूर्वकाले इति तत्र किं भवति, त्वा प्रत्ययः भवति। त्वा प्रत्ययः भवति चेत् क्रम त्वा इति तिष्ठति। तत्र उदितो वा इति इट् न भवति इति पक्षद्वयम्। उदितो वा विकल्पेन इट् भवति। अतः इट् न भवति चेत् अनुनासिकस्य क्विजलोः किञ्चित् नित्यं दीर्घः भवति। अत्र अनुनासिकस्य क्विजलोः इति सूत्रेण नित्यं नित्यं दीर्घः भवति। तस्य अत्र अनेन सूत्रेण क्रमश्च क्वि इति सूत्रेण विकल्प्यते उपधा दीर्घः। अत्र नित्यं भवितुमर्हति स्म। अनुनासिकस्य क्विचलोः किङिति इति नित्यं तत्र किं भवति, नित्यम् अत्र उपधा दीर्घः भवति, तद् विकल्प्यते। विकल्प्यते चेत् क्रा इति भवति, क्रा इति भवति, अनन्तरं म भवति, अनन्तरं त्वा इति भवति, क्राम त्वा इति भवति। क्राम त्वा इति स्थिते तत्र किं भवति, तत्र अनुस्वारः, अनुस्वारस्य परसवर्णः अपि भवति चेत् क्रा इति भवति, तदा न भवति, अनन्तरं त्वा भवति इति एकं रूपं भवति। क्रान्त्वा इति रूपं भवति, क्रान्त्वा इति एकं रूपं भवति। तदेव तत्र दर्शितमस्ति, क्रान्त्वा इति। वैकल्पिक दीर्घः अस्ति अत्र। कर्मधातोः वैकल्पिकः दीर्घः। यदि दीर्घः नास्ति तर्हि किं रूपं भवति, क्रन्त्वा इति रूपं भवति। क्रन्त्वा इति तत्र भवति इति द्वितीयं रूपं भवति। तदेव अत्र दर्शितमस्ति, भवन्तः पश्यन्तु। क्रान्त्वा इत्यपि रूपमस्ति, क्रन्त्वा इत्यपि रूपमस्ति। परन्तु अत्र एकः विषयः अस्ति, पश्यतु। झलि किम् इति सूत्रे झलादौ क्तिक् प्रत्यये परे इति किमर्थम् इति उक्तम्। तर्हि तत्र एवमस्ति, तस्य कारणम् एतदस्ति। तत्र क्रमधातु अस्ति, उदितो वा इति सूत्रेण तत्र विकल्पेन इडागमः अस्ति। पूर्वं यद् दत्तमस्ति तत्र किं नास्ति, इ नास्ति। इदानीं वयम् इ कृत्वा पश्यामः, इडागमं कृत्वा पश्यामः, तर्हि क्रा इति भवति, अनन्तरं इ भवति, इत्वा इति भवति। पश्यतु, अत्र झलादि अस्ति प्रत्ययः, त्वा इति साक्षात् भवति, झलादि अस्ति। अत्र झलादि नास्ति, प्रत्ययः त्वा अस्ति, परन्तु झलादि नास्ति, इ अस्ति पूर्वं। तत्र तादृशस्थाने किं न भवति, तत्र क्रा नास्ति, क्रम इत्वा इति अस्ति। तर्हि अत्र झलादि किं नास्ति, अत्र झलादि प्रत्ययः परे नास्ति। झलादि प्रत्ययः परे नास्ति इति कृत्वा तत्र किं न भवति, तत्र अयं दीर्घः न भवति। तस्मात् किं भवति, तत्र रूपम् एवं भवति, क्रमित्वा इति भवति। तर्हि अत्र रूपत्रयं भवति। किं किं भवति, रूपत्रयं। क्रान्त्वा इत्यपि रूपमस्ति, क्रन्त्वा इत्यपि रूपमस्ति, तत्र पुनः क्रमित्वा इत्यपि रूपमस्ति। इति त्रिधा रूपाणि भवन्ति। पूङ्श्च इति विकल्पेन इट् भवति। अत्र विकल्पेन इट् विधायकं सूत्रमस्ति, एतत् पूङ्श्च इति अस्ति। पूङ्श्च इति सूत्रं विकल्पेन इट् विधीयते। एतत् सर्वम् अत्र दत्तमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। क्रमत्वा, क्रामत्वा, क्रान्त्वा, क्रन्त्वा इत्यादि रूपाणि तत्र दर्शितानि। क्रमित्वा इति रूपत्रयमपि तत्र दर्शितमस्ति। भवन्तः यदा समयानुसारम् एतत् द्रष्टुं शक्यते चेत् पश्यतु। तत्र एतत् पूङ्श्च इति सूत्रं, पूङ्श्च इति सूत्रस्य एवमस्ति, पूङ्श्च क्त्वा निष्ठयोर्वा इडागमः भवति। पूङ्धातु, पूङ्धातोः पूङ्पवने इति धातुः अस्ति। पूङ्पवने, पूङ्पवने इति पू इति धातु। पूधातोः तत्र पूधातोः विकल्पेन इडागमः भवति। तर्हि पू इत्वा इति भवति। पू इत्वा इति भवति चेत् तत्र किं भवति, गुणः, पू इत्यस्य गुणः पो
इत्वा इति भवति, पोयित्वा इति भवति, अनन्तरम् अवादेशः पवित्वा इति रूपं भवति एकं। यदि इडागमः नास्ति तर्हि किं भवति? पूत्वा इति एकं रूपं भवति। एवं रूपद्वयं भवति तत्र, पूत्वा इति भवति। तदेव तत्र एतद् दर्शितमस्ति। अत्र रूपद्वयं पवित्वा पूत्वा इति रूपद्वयं तत्र दत्तमस्ति इति तावदेव तस्य विवरणमस्ति। तदनन्तरं जान्तनशां विभाषा इति अग्रिमं सूत्रम्। जान्तानां नशेश्च नलोपो वा स्यात् पित् परे इति अस्ति। जान्तानां सूत्रमस्ति, पश्यतु अत्र। जान्तनशां विभाषा इति अस्ति। जान्तनशां विभाषा अर्थात् जकारान्तधातूनां विषये। एतदनन्तरं भवता एक टेबल निर्माणं करणीयं भवति, कुत्र कथं रूपाणि भवन्ति। त्वा विषयः पुनरपि अहं वदामि, रिपीट् करोमि, महान् दीर्घः विषयः। एतद् उत्तरकृदन्तप्रकरणस्य अत्यन्तं महत्त्वपूर्णः भागः अस्ति एषः। जान्तनशां विभाषा इति एकः नियमः। जकारान्तधातूनां विषये तथा नश् इत्यस्य विषये त्वा प्रत्यये परे उपधा नकारस्य वैकल्पिकः लोपः भवति इति अस्ति। अपरः विषयः, यः धातुः जकारान्तः भवति तेषां विषये। अनन्तरं नश् इत्यस्य विषये च त्वा प्रत्यये परे उपधा नकारस्य किं भवति? वैकल्पिकः लोपः भवति इति अस्ति। विकल्पेन लोपः भवति इति सूत्रः। जान्तानां नशेश्च नलोपः वा स्यात् तिप् प्रत्यये परे इति सिद्धान्तकौमुद्याम् अस्ति। तत्र पश्यतु, उदाहरणानि दत्तानि सन्ति, पश्यतु। एवमस्ति, भञ्ज इति धातुः अस्ति। पश्यतु, भञ्ज इति धातुः अस्ति। भञ्जत्वा, भञ्जत्वा एवं पश्यति। जान्तनशां विभाषाः इति सूत्रेण तत्र विकल्पेन नकारलोपः भवति। तर्हि किं भवति? विकल्पेन नकारलोपे भजत्वा इति भवति। चोः कुः इति कुत्वं भवति चेत् भगत्वा इति भवति। तस्य पुनः चर्त्वं भवति चेत् भक्त्वा इति भवति। एवं परिचयः इति एकं रूपं भवति, भक्त्वा। भवतां पुस्तके अस्ति भक्त्वा इति प्रथमं रूपम् एतदस्ति। द्वितीयं रूपम् अस्ति भङ्क्त्वा इति। तत् कथं भवति? तत्र तु नकारस्य लोपः नास्ति, तत्र नकारलोपः न भवति। तर्हि भञ्जत्वा, एतत् त्वा, तत्रापि चोः कुः इति कुत्वं भङ्गत्वा। तत्र नश्चपदान्तस्य झलि इति सूत्रेण तत्र अनुस्वारः, तत्र भङ्क्त्वा अनुस्वारस्य इ परसवर्णः, अनन्तरं चोः खरिच इति चर्त्वं, तर्हि भङ्क्त्वा इति भवति। एवं रञ्ज धातोः अपि रङ्क्त्वा, रक्त्वा इति रूपद्वयं भवति। नश् धातु नशत्वा इति अस्ति। नशत्वा इत्यत्र किं भवति? नश इति नश अदर्शने इति अस्ति। नकारस्य स्थाने नकारदेश, नश धातु। नशत्वा इति स्थिते तत्र एकः नुमागमः भवति। नश धातोः नुमागमः अस्ति। तत्र सूत्रमस्ति मस्जि नशोर् झलि इति सूत्रम्। एतत् सूत्रं भवन्तः द्रष्टुं शक्नुवन्ति। मस्जि नशोर् झलि इति सूत्रेण झलादि प्रत्यये परे नश् धातोः नुमागमः भवति। तर्हि न श इति भवति। एतदेव इदं रूपम् अत्र दर्शयति। इदं प्रक्रिया न श इति भवति। तत्र जान्तनशां विभाषा इति सूत्रेण एकस्य नकारस्य लोपः भवति। तर्हि नशत्वा इति भवति। नशत्वा इति स्थिते वैकल्पिकमस्ति।
वैकल्पिकमस्ति। यदि लोपः न भवति चेत् नंश्त्वा। तत्र ब्रश्च ब्रश्च इति सूत्रेण शकारस्य शकारः, तर्हि नष्ट्वा इति भवति तत्र, एवं नंष्ट्वा इति रूपद्वयं भवति। तत्र पूर्णप्रक्रिया अत्र दत्ता अस्ति इति कृत्वा विशेषतया मया इदानीं दर्शनीयं नास्ति, लेखनीयं नास्ति। अत्र अस्ति प्रक्रिया, पश्यतु। तत्र नकारस्य लोपपक्षे नष्ट्वा इति रूपं भवति, नकारस्य लोप अभावपक्षे नंष्ट्वा इति रूपं भवति। इति शकारस्य शकारः। नकारश्रवणपक्षे नश्चपदान्तस्य झलि इति सूत्रेण अनुस्वारः, उभयोरपि पक्षयोः ष्टुनाष्टुः इति सूत्रेण ष्टुत्वे तकारस्य टकारादेशः, त्वा इत्यस्य तकारस्य टकारादेशः भवति। तर्हि नष्ट्वा इत्यपि रूपमस्ति, तत्र पुनः नंष्ट्वा इत्यपि रूपमस्ति इति एतस्य उदाहरणम् अस्ति। अत्र एतस्मिन् सूत्रे इतोपि विवरणानि दत्तानि सन्ति, तदेव इदानीं पङ्क्त्वा एतद् अभवत्। तत्र एतावत्पर्यन्तम् अस्ति। पश्यतु, एतदभवत् मस्जिनशोः इति नुम्, तस्य पक्षे लोपः नंष्टा नंष्ट्वा इति अभवत्। एतावत्पर्यन्तं तस्य। अत्रापि रथादिभ्यश्च इति सूत्रेण इट् पक्षे तत्र इतोपि एकमस्ति, तत्र रथादिभ्यश्च इति एकं सूत्रम्। तेन सूत्रेण इडागमः भवति चेत् तत्र विकल्पेन इडागमः भवति। रथादिभ्यः इति तत्र सूत्रं सिद्धान्तकौमुद्यां दर्शयामि। एतत् पश्यतु, रथादिभ्यश्च इति सूत्रम्। तत्र एवमस्ति, आलिङ्गनम् अस्मिन् अर्थे प्रयुज्यमानात् शिशुधातोः विहितस्य स्लिप् प्रत्ययस्य क्स क्षम्यतां सूत्रम्। एकक्षणं, रथादिभ्यश्च क्लिक् करोतु चेत् किमर्थम् एतदागच्छति? कुत्रचित् तत्र संख्यादर्शने तत्र दोषः जातः अस्ति। अहं तत्र एतत् क्लिक् करोमि चेत् अन्यत्र गच्छति। एनिवे अहं वदामि, रथादिभ्यश्च इति सूत्रेण इडागमः भवति। इडागमपक्षे तत्र किं भवति? नश् धातु दर्शयामि। नश् धातु, नश् इति धातुः अस्ति, तस्मात् इडागमः भवति। इडागमपक्षः रथादिभ्यश्च इति सूत्रमस्ति। रथादिभ्यश्च इदं सूत्रं, रथादिभ्यश्च इति सूत्रं। रथहिंसा सिद्ध्योः इत्येवं उत्तरस्य बलादेरार्थधातुकस्य वा इडागमो भवति इति अस्ति। तत्र गणः अस्ति। कुतः? रथहिंसादिभ्यो इत्येवमादिभ्यो अष्टाभ्यो उत्तरस्य वलादेः आर्धधातुकस्य वा इडागमः भवति। विकल्पेन इडागमविधायकं सूत्रमस्ति। सूत्रमनन्तरं भवन्तः पश्यन्तु। नश् इति तत्र अन्तर्भवति। तर्हि नश् इति धातोः इट् पक्षः भवति। इट् पक्षः भवति चेत् इत्वा इति भवति। नश् इत्वा इति रूपं भवति। नश् इत्वा इत्यत्र किं भवति? नश् इत्वा इत्यत्र नशित्वा इति रूपं भवति। नश् इत्वा नशित्वा इति रूपं। नशित्वा इत्यपि रूपमस्ति। तर्हि अत्र पश्यतु, रूपत्रयम् अत्र अस्ति। नष्ट्वा इति अस्ति, नष्ट्वा इति अस्ति, नंष्ट्वा इति अस्ति, तदनन्तरं नशित्वा इत्यपि अस्ति। अत्र रूपद्वयं, नंष्ट्वा अनन्तरं नष्ट्वा अनन्तरं नशित्वा इति तत्र रूपत्रयम् आहत्य अस्ति। अस्मिन् प्रकरणे एकं वार्तिकं झलादाविति वाच्यम् इति एकं वार्तिकं।
जलादाविति वाच्यम् इति एकं वार्तिकम्। तत्र एवमस्ति, जलादाविति वाच्यम् इत्यस्य जान्तनशां विभाषा सूत्रे यः नकारलोपः भवति तत्र झल् प्रत्यये परे एव भवतु इति। जलादौ इति वाच्यम् इति उक्तम्। जलादौ इति वाच्यम् इति। तत्र पश्यतु, जान्तनशा विभाषा इति नलोपविकल्पः जलादौ इत्यर्थः। जलादि प्रत्यये भवति परति इत्युक्ते इडागमः भवति चेत् मा भवतु इति तस्य कथनस्य आशयः। जलादि प्रत्यये परे इत्युक्ते त्वा साक्षात् भवति चेत् भवति, यदि तत्र सेट् भवति चेत् न भवति, इडागमः भवति चेत् झलादि न भवति। तत्र अयं नकारलोपविकल्पः लोपविकल्पः न भवति इति अस्ति। यदा अत्र पश्यतु, जान्तनशा विभाषा इति तत्र उक्तं पूर्वम्, अर्थात् जकारान्तधातूनां नश् इत्यस्य च तत्र किं भवति, विकल्पेन नकारस्य लोपः भवति इति उक्तम् उपधानकारस्य। परन्तु सः लोपः सेटि न भवति, जलादौ एव भवतु इति तत्र किं वार्तिकम्। तेन किं भवति इत्युक्ते, यदा अञ्चित्वा इति अस्ति, यदा पश्यतु अत्र अहं दर्शयामि, अञ्च धातु, अञ्च धातु कथं भवति, अञ्च धातु अञ्जु इति धातु, अञ्जु व्यक्ति व्यक्तिं रक्षण कान्ति गतिषु इति धातु, अञ्जु इति धातु, आ न अनन्तरं जु इति अस्ति, अञ्जु धातु अस्ति। अञ्जु धातु अस्ति चेत् तत्र किम् अवशिष्यते, जु अञ्ज इति अवशिष्यते। तर्हि जकारान्त धातु अस्ति, जकारान्त धातु अस्ति अञ्च, अञ्च इति जकारान्त धातु अस्ति, तस्य इडागमः भवति, अञ्च धातोः इडागमः भवति। इडागमः भूत्वा तत्र किं भवति, अञ्ज इत्वा इति भवति। अहं नकारं बुद्ध्या दर्शितवान्, नकारः अस्ति परन्तु वस्तुतः मूलतः तत्र नकारः, प्रयोगे अञ्ज इति वयं वदामः, तत्र नकारः अस्ति, एतत् नकारः अस्ति, अत्र नकारः एव अस्ति। तर्हि अञ्ज इत्यस्य नकारस्य किं भवति, अत्र पश्यतु, तत्र झलादि प्रत्ययः परे नास्ति, झलादि प्रत्ययः परे नास्ति, अत्र इ मध्ये अस्ति, इ अस्ति इति कृत्वा तत्र झलादित्वं नास्ति, तस्मात् तत्र नकारस्य लोपः न भवति। न भवति चेत् तत्र किं भवति, अञ्चित्वा इत्येव रूपं भवति, अञ्चित्वा इति रूपं भवति। इदं रूपं तत्र दत्तमस्ति, भवन्तः पश्यतु, अञ्चित्वा इति रूपमस्ति। तस्मादेव उक्तं जलादौ इति वाच्यं न इह अञ्चित्वा इति। ऊदित्वाद् वेट् इति अस्ति, ऊदित्वाद् वेट् इति अस्ति, पक्षे अक्त्वा, अञ्चु तस्यैव धातोः विषयः, तत्र किं भवति, ऊदित् अस्ति धातु, अञ्जु इति धातु, अञ्जु इति धातु ऊकारः इत्यस्ति तत्र, तस्मादेव ऊदित् इति वदति। अञ्जु धातु ऊदित् अस्ति, तस्य तत्र किं भवति, विकल्पेन इडागमः भवति। मूलधातु किमस्ति, अञ्जु इति तत्र दर्शितं मया, एवमस्ति मूलधातु, ऊदित् अस्ति, ऊदित् अस्ति चेत् तत्र एवमस्ति, स्वरति सूति सूयति घूञूतितो वा इति सूत्रेण विकल्पेन इडागमः भवति, विकल्पेन इडागमः भवति। पूर्वम् इडागमपक्षः दर्शितः, अञ्जु इत्वा इति इडागमपक्षः। यदि इडागमः नास्ति, इडागमः नास्ति चेत् किं भवति, अञ्च अनन्तरं साक्षात् त्वा भवति, अञ्च त्वा भवति। अञ्च त्वा भवति चेत् तत्र किं भवति, अञ्च त्वा इति भवति चेत् तत्र जकारान्तकारणेन जान्तनशां विभाषा इति धातोः नकारस्य विकल्पेन लोपः भवति। नकारस्य धातोः विकल्पेन लोपः भवति चेत् ज अनन्तरं त्वा भवति, द्वितीयपक्षः।
पश्यतु अज त्वा इति जकारस्य कुत्वं भवति जकारस्य कुत्वं भवति चेत् तत्र किं भवति अ अनन्तरं ग अनन्तरं त्वा इति भवति एवं भवति गकारस्य कुत्वं भवति तर्हि अक्त्वा इति एकं रूपं भवति अक्त्वा इति एकं भवति कारण तत्र जान्तनशां विपाशा इति सूत्रेण वैकल्पिकलोपः अस्ति अञ्च यदि यदि तत्र नकारस्य लोपः न भवति चेत् आ न ज अनन्तरं त्वा इति भवति तत्र पुनः किं भवति तत्र जकारस्य स्थाने कुत्वं भवति आ न ग अनन्तरं त्वा इति भवति खरिच इति सूत्रेण कुत्वं तत्र चर्त्वं भवति तर्हि आ न क अनन्तरं त्वा इति भवति इदानीम् अनुस्वारस्य पूर्वस्व अनुस्वारस्य अनुस्वारस्य परसवर्णः इति तत्र किम् एतत् एतत् नकारस्य लोपः न भवति तर्हि तत्र परसवर्णत्वं भवति परसवर्णत्वं भवति चेत् अङ्क्त्वा इति भवति आ ङ इति भवति आ ङ अनन्तरं क अनन्तरं त्वा अङ्क्त्वा इति रूपं भवति तर्हि कति रूपाणि भवन्ति इति पश्यतु अञ्चित्वा इति रूपमस्ति अञ्चित्वा इति रूपमस्ति तदनन्तरं पुनः अक्त्वा इति रूपमस्ति तदनन्तरं पुनः अङ्क्त्वा इति रूपमस्ति पुनः एवम् अग्रिममेकं दर्शयति तत्र किम् एकं दर्शयति जनसनघनां सञ्चलोः इति सूत्रं स्मारयति आचार्यः आत्मविधायकं सूत्रमस्ति एतत् सूत्रम् अत्र आचार्यः स्मारयति तत्र किं सूत्रमस्ति इदं सूत्रं स्मारयति एकक्षणं दर्शयामि इदं सूत्रं जनसनघनां सञ्चलोः इति सूत्रम् तत्र किमस्ति झलि किङ् इति चेत् जन सन घन इत्येतेषाम् अङ्गानां सनि झलादौ किङ् इति झलादौ प्रत्यये परतः आकारः आदेशः भवति इति उक्तम् आकारः आदेशः भवति यदा आकारः आदेशः भवति इति सरलमस्ति अहं तदपि दर्शयामि किञ्चित् एतत् समापयामः वयं खन धातु भवति तस्मात् त्वा प्रत्ययः भवति खन धातोः त्वा प्रत्ययः भवति उदितो वा इति सूत्रेण विकल्पेन इडागमः भवति चेत् किं भवति ख न इ त्वा इति भवति खनित्वा इति एकं रूपं भवति खनित्वा इति भवति यदि इडागमः नास्ति चेत् ख न इति भवति त्वा भवति इदानीं झलादि प्रत्ययः परे अस्ति तत्र किं भवति अनेन सूत्रेण जनसन इत्यादि सूत्रेण नकारस्य स्थाने आकारः आदेशः भवति नकारस्य स्थाने भवति तर्हि खा इति भवति अनन्तरं त्वा इति भवति खात्वा इति रूपं भवति एतदेव अत्र दर्शितमस्ति पश्यतु खात्वा इत्यपि एकं रूपमस्ति खनित्वा इत्यपि रूपमस्ति एवं द्यति स्यति इत्यादि उदाहरणानि सन्ति तत्र ईत्वं विधीयते द्यति स्यति इत्यादि सूत्रेण तत्र ईत्वं विधीयते पश्यतु अत्र एतद् ईत्वविधायकं सूत्रमस्ति द्यति स्याति मा स्था इत्येतेषाम् अङ्गानाम् इकार आदेशः भवति इति अस्ति तकारादौ किति परे इति अस्ति तेन कारणेन तत्र दित्वा इति उदाहरणं भवति सित्वा इति उदाहरणं भवति मित्वा इति उदाहरणं भवति स्थित्वा इति उदाहरणं भवति तत्र इकार आदेशः भवति एकम् उदाहरणम् अहं दर्शयामि यदा उदाहरणं दो अवघण्टने इति धातु एकं पश्यामः चेत् अन्यत् सर्वं भवति तर्हि दो इति धातु भवति तस्य आदेशे उपदेशे अशिति इति सूत्रेण आकार आदेशः भवति दा धातोः त्वा इति भवति
सा धातोः त्वा इति भवति। अत्र आकारस्य स्थाने अनेन सूत्रेण द्यतिष्यति इति सूत्रेण इकारादेशः क्रियते। तर्हि किं रूपं भवति? दित्वा इति भवति। एवं सा धातु अस्ति चेत् सित्वा इति भवति। मा धातु अस्ति चेत् मित्वा इति भवति। सा धातु अस्ति चेत् स्थित्वा इति रूपं भवति। तत्र सर्वत्र इदं सूत्रं तत्र प्रमाणं। यदा सा धातु वयं वदामः स्थित्वा इति वदति, तर्हि कथं स्थित्वा इति भवति? तत्र इकारादेशः भवति आकारस्य स्थाने। सूत्रम् एतत्। यतिष्यति मा स्थामित्तिकिति। इदं सूत्रं तत्र प्रमाणमस्ति। एतावदेव तत्र अस्ति। दधादेर्हिः इति किञ्चित् अस्ति, तत्रापि धा धातोः स्थाने हि आदेशः भवति। एतदपि पश्यतु। दधादेर्हिः धा धातोः स्थाने किं भवति? हिः आदेशः भवति। यदा धान्यधारणपोषणयोः इति धातु, धा धातु, धा धातोः हि आदेशः भवति चेत् धा त्वा इत्यस्य स्थाने हि त्वा इति भवति। हित्वा इति रूपं भवति। अत्र धा धातु, तत्र धा धातोः हि आदेशः भवति, तर्हि हित्वा इति रूपं भवति। एतावदस्ति तस्य वयम् अत्र तिष्ठामः। शान्तिमन्दिरेण सर्वे भवन्तु सुखिनः, सर्वे पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः। धन्यवादः।